देवी नारायणीयं दशकं 25। अतामरा शत्रुविनाशतृप्ताः चिराय भक्त्या भवतीं भजन्तः मर्दि भवद्भक्तिहृदक्रमेण पुनश्च दैत्याभिभवं समीयुः शुम्भो निशुम्भश्च सहोदरौ स्वैः प्रसादितात् पद्मभवात् तपोभिः स्त्रीमात्रवध्यत्वमवाप्य देवान् जित्वा रणे अद्युषुतुरैन्द्रलोकं भ्रष्टश्रियस्ते तु गुरूपदेशात् हिमाद्रिमाप्तानुनुवुः सुरास्त्वां तेषां पुरश्चाद्रिसुता विरासीत् स्नातुं गता सा किल देवनद्यां तद्देहकोशात् त्वमजा प्रजाता यतः प्रसिद्धा खलु कौशिकीति महासरस्वत्यभिधां ददाना त्वं राजसी शक्तिरितीर्यसे च हिमाद्रिशृङ्गेषु मनोहराङ्गी सिंहाधिरूढा मृदुगानलोला श्रोत्राणि नेत्राणि अपि देहभाजां चकर्षिताष्टदश बाहुयुक्ता विज्ञाय शुम्भः किल दूतवाक्यात् त्वामोहनाङ्गीं दयितां चिकीर्षुः त्वदन्तिके प्रेषयति स्म दूतान् एकैकशः स्निग्धवचो विलासान् त्वां प्राप्यते कालिकया समेताम् एकैकशः शुम्भगुणान् प्रभाष्य पत्नी भवस्येति कृतोपदेशाः तत्प्रातिकूल्यात् कुपिता बभूवुः शुम्भाज्ञया धूम्रविलोचनाख्यो रणोद्यतः कालिकया हतोऽभूत् चण्डं च मुण्डं च निहत्य काली त्वत्फालजातद्रुधिरं पपोच चामुण्डिकेति प्रतिता ततः सा त्वां रक्तबीजोदयुयुत्सुराप यद्रक्तबिन्दुद्भव रक्तबीजसङ्कैर्जगद्व्याप्तम् अभूतशेषं ब्रह्मेन्द्रपाश्यादिकदेश देवशक्तिकोट्यो रणं चक्रुररातिसङ्गैः तत्सङ्गरं वर्णयितुं न शक्तः सहस्रजिह्वोऽपि पुनः किमन्ये रणे अतिघोरे विवृताननासा काली स्वजिह्वां खलु चालयन्ति त्वच्चस्त्रकृता किल रक्तबीजरक्तं पपो गर्जन भीतदैत्य त्वया निशुम्भस्य शिरो निकृत्तं शुम्भस्य तत्कालिकयापि चान्त्ये अन्ये असुरास्त्वां शिरसा प्रणम्य पातालमापो त्वदनुग्रहेण हतेषु देवा रिपुषु प्रणम्य त्वां तुष्टुवो स्वर्गमघुः पुनश्च ते पूर्ववद्यज्ञः वीर्गरन्तो भूमो अवर्षन् जगृषुश्च मर्त्याः मातर्मदीये हृदि सन्ति दम्भ दर्पाभिमानाद्यसुरा बलिष्ठाः निहत्य तान् देहि अभयं सुखं च त्वमेव माता मम ते नमोऽस्तु सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते जय आदिपराशक्ति की जय।